श्री आदिशङ्कराचार्यविरचिता श्री गुरुपादुकास्तोत्रम्। अनन्त संसार समुद्रतारा नौकायिताभ्यां गुरुभक्तिदाभ्यां वैराग्यसाम्राज्यदपूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्याम्। कवित्ववाराशिनिशाकराभ्यां दौर्भाग्यदावां बुधमालिकाभ्यां दूरीकृतानम्रविपत्तिभ्यां नमो नमः श्री गुरुपादुकाभ्याम्। नताययोः श्रीपतितां समीयुः कदाविदप्याशु दरिद्रवर्याः मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्री गुरुपादुकाभ्याम्। नालिकनिनाश पदाहृताभ्यां नानाविमोहादिनिवारिकाभ्यां समज्जनाभीष्टततिप्रदाभ्यां नमो नमः श्री गुरुपादुकाभ्याम्। नृपालिमौलिव्रज रत्नकान्ति सरिद्विराजात् झषकन्यकाभ्यां नृपत्वदाभ्यां नतलोकपङ्कतेः नमो नमः श्री गुरुपादुकाभ्याम्। पापान्धकारार्कपरम्पराभ्यां तापत्रयाहीन्द्रखगेश्वराभ्यां जाड्याब्धिसंशेषणवाडवाभ्यां नमो नमः श्री गुरुपादुकाभ्याम्। शमादिषट्करपदवैभवाभ्यां समाधिदानव्रतदीक्षिताभ्यां रमाधवान्ध्रिस्थिरभक्तिदाभ्यां नमो नमः श्री गुरुपादुकाभ्याम्। स्वारापराणाम् अखिलेष्णदाभ्यां स्वाहा सहायाक्षदुरन्धराभ्यां स्वान्ताच्छभावप्रदपूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्याम्। कामाद् सर्वव्रजगारुडाभ्यां विवेकवैराग्यनिधिप्रदाभ्यां बोधप्रदाभ्यां द्रुतमोक्षदाभ्यां नमो नमः श्री गुरुपादुकाभ्याम्। इति श्री आदिशङ्कराचार्यविरचिता श्री गुरुपादुकास्तोत्रं सम्पूर्णम्।